पुष्पदन्त उवाच महिम्न पारं ते परमविदुषो यद्य सदृशी स्तुतिरब्रह्मादीनामपि तदवसन्नास्त्वयि गिर अथा वाच सर्वस्वमतिपरिणामावदी गृणन् ममाप्येष स्तोत्रे हरनिरपवादपरीकर अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य अतीतः पन्थानं तव च महिमावाङ्मनस्यो रतदवावृत्त्यायं चकितम्भिधत्ते श्रुतिरपि स स्तोतव्य कस्य स्तोतव्यकतिविधगुणकस्य विषय पदे त्वर्वाचीने पतति नमनः कस्य न वच ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य नमस्ते अस्तु रुद्ररूपेभ्य मधुस्वीतावाचः परममृतम् निर्मितवतस्त्व ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेताम् वाणीम् गुणकथन् पुण्येन भवत पुनामीत्यर्थे अस्मिन् पुरमथन् बुद्धिर्व्यवसिता ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य तवैश्वर्यं यत जगदुदयरक्षा प्रलयकृत्रैवस्तु व्यस्तन्ति सृषु गुण्भिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणिम् विहन्तुम् व्याक्रोशिम् विददत इहेके जडदियम् अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वशर्वेभ्यो इमेह रुद्ररूपेभ्यमेह किङ्काय स खलु किमुपाय त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अत कैश्वर्ये तवै यन्नवसरदुस्थो हत धिय कुतर्कोऽयं कांक्षीन्मुखरयति मोहाय जगत ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य नमस्ते नमस्तेऽस्तु रुद्ररूपेभ्य अजन्मानो लोका किमवन्तोऽपि जगतामधिष्ठातारम् किम्भवृर्णादृत्य भवति अनीशो वा कुर्याद्भुवनजननेकः परिकरो यतो मन्दास्त्वम् संशेरत इमे ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्व सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्य त्रयीसाङ्ख्यम् योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनाम् वैचित्र्याद्रीजुकुटिलनापथजुषाम् नृणामे को गम्यस्त्वमसि पयसामर्णव इव अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्य महोक्षः कटवाङ्गम् परशुरजिनम् भस्मफणिना कपालम् चेति यत्त वरदतन्त्रोपकरणम् सुरास्ताम् ताम् वृद्धिम् दधति च न हि स्वात्मा रामं विषयम् ऋगतृष्णा भ्रमयति ओम अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य ध्रुवं कश्चित् सर्वं सकलं परस्त्वध्रुवमिदम् परो ध्रुव्या ध्रुव्ये जगति गदति व्यस्तविषये समस्ते अप्येतस्मिन् पुरमथन्तैर्विस्मित इव स्पुवञ्जिहेमि त्वं न खलु ननु मुखरता। ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य तवैश्वर्यं यत्नादयदुपरि विरिञ्चो हरिरध परिच्छेतुम् याता वनलमनल स्कन्धवपुषा ततो भक्ति श्रद्धा बर्गुरुगृणदभ्याम् गिरिशयत स्वयं तस्ते ताभ्याम् तव किमनो वृत्तिर्न फलति ओम् अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्य अयत्मादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद् बाहून् भृतरन् कण्डू परवशान् शिरः पद्मश्रीनिरचितचरणाम्भोरो बले स्थिरायास्तद्भक्तेऽस्त्रिपुरहरविस्फूर्जितमिदम् ओम् अघोरेभ्यो अतघोरेभ्यो घोरेभ्यो घोरघोरकरेभ्य सर्वेभ्य सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य अमुष्य त्वत सेवासमधिगतसारम् भुजुवनम् बलात् कैलासेऽपि त्वददिवसतो विक्रमयत अलभ्यापाताले अपयल सचलिताङ्गुष्ठुशिरसि प्रतिष्ठा तवैयासीदध्रुवमुपचितो मोहयति फल अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्य नो वरद वरदपरमोच्चैरपि सति मधश्चक्रे बाणा परिजनविधेयस्त्रिभुवन नातचित्रं तस्मिन् वरिवसीतरी तव चरण्यो न कस्याप्योन्नत्ये भवति शिरसत्वयवनती ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्य अकाण्ड ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्या विषं संहृत्वत सकल्माशकण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यवसनिना ओम् अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्य असिद्धार्थ नैव क्वचिदपि स देवासुरनरे निवर्तम् ते जगति जैनो यस्य विशिखा स पश्यानि त्वामितरसुरसाधारणम् भूत स्मरः स्मर्तव्यात्मा न हव शिशुपथ्य परिभव ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यः नमस्ते अस्तु रुद्ररूपेभ्य महीपादाघातादव्रजति सहसा संशयपदम् पदम् विष्णुर्भ्राम्यद्भुजपरिगुरुगुणग्रहगणम् मुहुर्दोर्दौ सत्यं यात्य निभृतजटा तटा जगदरक्षायै तु नटसी ननु वामेव विभृता अघोरेभ्यो अथ घोरेभ्यो घोरघोरकरेभ्य सर्वेभ्य सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्य वियदव्यापीतारागणगुणितफेनादगमरुचि प्रवाहो वारां यः पृषतलभो दृष्टशिरसिते जगदद्वीपाकारम् जलदिवलयम् तेन कृतमी दयनेनैवोन्नेयम् द्रितमहिमा दिव्यम् तव वपुः ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्य रथः क्षोणीयन्ताशतधृतिर्गेन्द्रो धनुरतो रथाङ्गे चन्द्रार्को रथचरणपानीशर इति दिधक्षोऽस्ते कोऽयं त्रिपुरतृणमाडम्बरविधीत् विधेये क्रीड्यन्त्यो न खलु परतन्त्रा ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य हरिस्ते साहस्रम् कमलबलिमाधाय पद्यो यदि कोने तस्मिन् निजमुदहरनेत्रकमलम् गतो भक्त्युद्रेका परिणतीमसोचप्रवपुषा त्रयाणाम् रक्षायै त्रिपुरहर जागर्ति जगतामा ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य क्रतो सुप्ते जाग्र त्वमसि फलयोगे क्रतुमताम् त्वकर्म प्रध्वस्तम् फलति पुरुषाराधनमृते अथ सत्त्वम् सम्प्रेक्षय क्रतुषु फलदान प्रतिभुवन् श्रुतश्रद्धा बद्धवा दृढपरिकर कर्मसूजना ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्य प्रिया दक्षो दक्ष क्रतुपतिरधीशस्तनुभृता मृषीणामातरविजयम् शरणदसरस्य सुरगणा क्रतुभ्रेश सत्त्वत क्रतुफलधानव्यसनिनो ध्रुवम् कर्तु श्रद्धा विदुरमभिचाराय हिमका ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य प्रजानाथं नाथ प्रसभम्भिकम् स्वां दुहितरम् गतम् रोहितभूताम् रिरमयिष्यौ मृष्यस्य वपुषा धनुषपाणिर्यातम् दिवमपि स पत्राकृतममुम् प्रसन्तम् ते अद्यापि त्यजति न मृगव्याधरभस ॐ अघोरेभ्यो अथ घोरेभ्यो सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्य स्वलावण्यन्शंसाधृतधनुषमहनाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथम् पुष्पायुधमपि यदि देवी निरत देवीयमनिरतदेहार्दघटना भवैति त्वामधावत वरदमुग्धायुवत्या अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य श्मशानेष्व क्रीडा स्मरहरपिशाचा सहचर चिताभस्मालीपसिगपेन्द्रिकरोटी परिकर अमङ्गल्यम् शीलम् तव भवतु नामैव अखिलम् तथापि संवृतॄणाम् वरद परमं मङ्गलमसी ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्य मनः प्रत्यकचित्ते सविधं वधातमरुत प्रहृष्य द्रोमाण प्रमदसमिनपसङ्गितदृशा यदालोक्यह्लादम् हृद इव निमज्जामृतमये दधत्यन्त सतत्वं किमपीयमिंस्तत् किल् भवान् ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरपरेभ्य सर्वेभ्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य त्वमर्कसत्त्वम् सोमसत्त्वमसि पवनसत्त्वं हुतवः सत्त्वमापसत्त्वम् व्योमत्वमुधरणीरात्मा त्वमिति च परिच्छिन्नामेवम् त्वयि परिणता विभ्रतु गिरम् न विध्यस्तत्त्वम् व्यमिहा तु यत्त्वम् न भवसि अघोरेभ्यो अथ घोरेभ्यो घोरघोरपरेभ्य सर्वेभ्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य त्रयन्ति सौविद्धि त्रिभून्मथो त्रीनपि सुरा नकाराद्यै वर्णे स्थिर्भिर्भिदत तेन विकृति तुरीयं ते धाम ध्वनिविभिरु समस्तं व्यस्तं त्वां शरणद गृहाणातोमीति पदम् ओम् अघोरेभ्यो अत घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य भवः शर्वो रुद्रः पशुपतिरथो ग्रहसह महा तथा भीमेषा नावीति यद्भिधा नाष्टकमिदम् अमुष्मिन् प्रत्येकम् प्रविचरति देव श्रुतिरपि प्रियायास्मै धाम्ने प्रविहित नमस्योऽस्मि भवते ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो सर्व नमस्तेऽस्तु रुद्ररूपेभ्य नमो नेधिष्ठाय प्रियदवदभिष्ठाय च नमो नमः क्षोधिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदितमिति शर्वाय च नमः अघोरेभ्यो अत घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्ते रुद्ररूपेभ्य बहुलरजसे विश्वोत्पत्तो भवाय नमो नमः से तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोदृक्तो मृडाय नमो नमः प्रमहसि पदे निस्ते गुण्णे शिवाय नमो नमः ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य निष्परिणति चेतः क्लेशवश्यं क्वचेदम् क्व च तव गुणसीमो लङ्घिनी इति चकितम् मन्दीकृत्य माम् भक्तिराधाद वरदचरणयोस्ते वाक्यपुष्पोपहारम् ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य स्यात् कज्जलं सिन्धुपात्रे सुरतरुरशाखालेखनी पत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालम् तदपि तव गुणानमीश पारम् न याति अघोरेभ्यो अत घोरेभ्यो तरेभ्य सर्वेभ्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य असुरसुरमुनिन्दे रचितसेन्दुमूले ग्रथितगुणमहिन्नो निर्गुणस्येश्वरस्य सकलगुरुवरिष्ठपुष्पदन्ताभिधानो रुचिर्मलघोरिते स्तोत्रमेतच्चकार ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य अहर्हर् न धुर्जटे स्तोत्रमेतत् पठति परं भक्त्या शुद्धचित्तपुमानयः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतर्धनायु पुत्रवान् कीर्तिमांश्च ॐ अघोरेभ्यो अथ घोरेभ्यो घोरघोरभ्य सर्वेभ्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य महिषाना परो देवो महिन्नो नापरास्तुति अघोरानापरो मन्त्रो नास्ति तत्त्वं परम् दीक्षादानं तपस्तीर्थम् क्रिया महिम् न हस्वपाठस्य कलाम्ना हर्तिषोडशी कुसुन्दशननामा सर्वगन्धर्वराज शिशुशशिधरमूलिर्देवदेवस्य दास सकलो निजमहिम्नाम् भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षीद दिव्यदिव्यम् महिम्ना सुरवरमुनिपूज्यम् स्वर्गमोक्षेकहेतुम् पठति यदि मनुष्य प्राञ्जलिर्नान्यचेता <Sweak> व्रजति शिवसमीपम् किन्नरे स्तूयमाना स्तवनमिदमनोघम् पुष्पदन्तप्रणीतम् असमाप्तमिदं स्तोत्रम् पुण्यम् गन्धर्वभाषितम् अनौपम्यम् मनोहारी शिवमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयो अर्पिता तेन देवेश प्रियतां मे सदा शिव तव न जानामि कीदृशोऽसि महेश्वरा यादृशोऽसि महादेव तादृशाय नमो नमः एककालम् द्विकालम् त्रिकालम् यः पठे नर सर्वपापविनिर्मुक्तशिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिरगतेन स्तोत्रेण किल विषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रिणीतो भवति भूतपते नमः पार्वती पतये शिव हर हर हर